शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे एकोनविंशोऽध्यायः। मैत्रेय उवाच अवधार्य विरिञ्चस्य निर्व्यलीक अमृतं वचः प्रहस्य प्रेमगर्भेण तद् अपाङ्गेन सह अग्रहीत्। ततः सपत्नं मुखतः चरन्तम् अकुतो भयं जघान उत्पत्य गदया हनौ असुरम् अक्षजः। सा हता तेन गदया विहता भगवत् करात् विघूर्णित अपतत् रेजे तद् अद्भुतम् इव अभवत्। स तदा लब्धतीर्थः अपि न बबाधे निरायुधम् मानयन् स मृधे धर्मं विश्वक्सेनं प्रकोपयन् गदायाम् अपविद्धायां हाहाकारे विनिर्गते मानयामास तद्धर्मं सुनाभं च अस्मरत् विभुः। तं व्यग्रचक्रं दितिपुत्र अधमेन स्वपार्षद मुख्येन विषज्जमानं चित्रा वाचः अतद्विदां खेचराणां तत्र अस्म आसन् स्वस्ति ते अमुं जहि इति। सतं निशाम्य आत्तरथाङ्गम् अग्रतः व्यवस्थितं पद्मपलाशलोचनं विलोक्य च अमर्ष परिप्लुत इन्द्रियः रुषा स्वदन्तच्छदम् आदशत् श्वसन् करालदंष्ट्रः चक्षुर्भ्यां सञ्चक्षाणः दहन् इव अभिप्लुत्य स्वगदया हतः असि इति आहनत् हरिं पदासव्येन तां साधो भगवान् यज्ञसूकरः लीलया मिषतः शत्रोः प्राहरत् वातरंहसम् आह च आयुधम् आधत्स्व घटस्व त्वं जिगीषसि इत्युक्तः स तदा भूयः ताडयन् व्यनदद् भृशं तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राह लीलया प्राप्तां गरुत्मान् इव
पन्नगीं स्वपौरुषे प्रतिहते हतमानः महासुरः न ऐच्छद् गदां दीयमानां हरिणा विगतप्रभः जग्राह त्रिशिखं शूलं ज्वलनलोलुपं यज्ञाय धृतरूपाय विप्राय अभिचरन् यथा तद् ओजसा दैत्यमहाभट अर्पितं चकासद् अन्तः ख उदीर्णदीधिति चक्रेण चिच्छेद निशातनेमिना हरिः यथा तार्क्ष्य पतत्रमम् उज्झितं वृक्णे स्वशूले बहुधारिणा हरेः प्रत्येत्य विस्तीर्णम् उरो विभूतिमत् प्रवृद्धरोषः स कठोरमुष्ठिना नदन् प्रहृत्य अन्तरधीयत असुरः तेन इत्थम् आहतः क्षत्तः भगवान् आदिसूकरः न अकम्पत मनाक् क्वापि स्रजा हत इव द्विपः अथ पुरुधा असृजन्मायां योगमायेश्वरे हरौ यां विलोक्य प्रजाः त्रस्ता मेनिरे अस्य उपसंयमं प्रववुः वायवः चण्डाः तमः पांसवम् ऐरयन् दिग्भ्यो निपेतुः ग्रावाणः क्षेपणैः प्रहिता इव द्यौः नष्टभगण अभ्र ओघैः सविद्युत् स्तनयित्नुभिः वर्षद्भिः पूय केश असृग्वित् मूत्र अस्तीनि च असकृत् गिरयः प्रत्यदृश्यन्त नाना आयुध मुचः अनघ दिग्वाससः यातु धान्यः शूलिन्यः मुक्तमूर्धजाः बहुभिः यक्षरक्षोभिः पत्ति अश्वरथ कुञ्जरैः आततायिभिः उत्सृष्टा हिंस्रा वाचः अतिवैशसाः प्रादुष्कृतानां मायानाम् आसुरीणां विनाशयत् सुदर्शन अस्त्रं भगवान् प्रायुङ्क्त दयितं त्रिपात् तदा दितेः समभवत् सहसा हृदि वेपथुः स्मरन्त्या भर्तुः आदेशं स्तनात् च असृक् प्रसुस्रुवे विनष्टासु स्वमायासु भूयः च आव्रज्य केशवम् रुषा उपगूहमानः अमुं ददृशे अवस्थितं बहिः तं मुष्टिभिः विनिघ्नन्तं वज्रसारैः अधोक्षजः करेण कर्णमूले अहन् यथा त्वाष्ट्रं मरुत्पतिः स आहतः विश्वजिता हि अवज्ञया परिभ्रमद्गात्र उदस्तलोचनः विशीर्णबाहु अङ्घ्रि शिरोरुहः अपतद् यथा नगेन्द्रः लुलितः नभस्वता क्षितौ शयानं तम् अकुण्ठवर्चसं करालदंष्ट्रं परिदष्टदच्छदम् अजादयो वीक्ष्य शशंसुः आगता अहो इमां को नु लभेत संस्थितिं यं योगिनः योगसमाधिना रहो ध्यायन्ति लिङ्गाद् असतः मुमुक्षया
तस्य एष दैत्यऋषभः पदा आहतः मुखं प्रपश्यन् तनुम् उत्ससर्जः। एतौ तौ पार्षदौ अस्य शापाद् यातौ असद्गतिं पुनः कतिपयैः स्थानं प्रपत्स्येते ह जन्मभिः। देवा ऊचुः नमो नमस्ते अखिलयज्ञतन्तवे स्थितौ गृहीत अमलसत्त्वमूर्तये। दिष्ट्या हतः अयं जगताम् अरुन्तुदः त्वत्पादभक्त्या वयम् ईश निर्वृताः। मैत्रेय उवाच एवं हिरण्याक्षम् असह्यविक्रमं स साधयित्वा हरिः आदिसूकरः। जगामलोकं स्वम् अखण्डित उत्सवं समीडितः पुष्कर विष्टर आदिभिः। मया यथा अनुक्तम् अवादि ते हरेः कृत अवतारस्य सुमित्रचेष्टितं। यथा हिरण्याक्ष उदारविक्रमः महामृधे क्रीडनवत् निराकृतः। सूत उवाच इति कौशारव आख्याताम् आश्रुत्य भगवत्कथां क्षत्ता आनन्दं परं लेभे महाभागवतः द्विज। अन्येषां पुण्यश्लोकानाम् उद्दाम यशसां सताम् उपश्रुत्य भवेन्मोदः श्रीवत्साङ्कस्य किं पुनः। योगजेन्द्रं जषग्रस्तं ध्यायन्तं चरणाम्बुजं क्रोशन्तीनां करेणूनां कृच्छ्रतः अमोचयद् द्रुतं। तं सुख आराध्यं ऋजुभिः अनन्य शरणैः नृभिः कृतज्ञः को न सेवेत दुराराध्यम् असाधुभिः। यो वै हिरण्याक्षवधं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायति अनुमोदते अञ्जसा विमुच्यते ब्रह्मवधाद् अपि द्विजाः। एतन्महापुण्यमलं पवित्रं धन्यं यशस्यं पदम् आयुः आशिषां प्राण इन्द्रियाणां युधि शौर्यवर्धनं नारायणः अन्ते गतिरङ्ग शृण्वताम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नाम 19विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे 19विंशोऽध्यायः। मैत्रेय उवाच अवधार्य विरिञ्चस्य निर्व्यलीकामृतं वचः प्रहस्य प्रेमगर्भेण तदपाङ्गेन सोग्रहीत्। ततः सपत्नं मुखतश्चरन्तम् अकुतो भयं जघानोत्पत्य गदया हनावसुरमक्षजः। सा हता तेन गदया विहता भगवत्करात् विघूर्णिता पतद्रेजे तदद्भुतमिवाभवत्। स तदा लब्धतीर्थोऽपि न बबाधे निरायुधं मानयन् समृधे धर्मं
विश्वक्सेनं प्रकोपयन् गदायामपविद्धायां हाहाकारे विनिर्गते मानयामास तद्धर्मं सुनाभं चास्मरद्विभुः तं व्यग्रचक्रं दितिपुत्राधमेन स्वपार्षदमुख्येन विषज्यमानं चित्रावाचोत तद्विधां केचराणां तत्रास्मासन् स्वस्ति ते मुञ्जहीति सतं निशां यात्तरथाङ्गमग्रतो व्यवस्थितं पद्मपलाशलोचनं विलोक्य चामर्षपरिप्लुतेन्द्रियो रुषा स्वदन्तच्छदमादशश्वसन् करालदंष्ट्रश्चक्षुर्भ्यां सञ्चक्षाणोदहन्निव अभिप्लुत्य स्वगदया हतोऽसीत्याहनद्धरिं पदासव्येन तां साधो भगवान् यज्ञसूकरः लीलया मिषतः शत्रोः प्राहरद्वातरं हसम् आह चायुधमाधत्स्व घटस्व तं जिगीषसि इत्युक्त स तदा भूयस्ताडयन् व्यनदद्भृशं तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राहलीलया प्राप्तां गरुत्मानिव पन्नगीं स्वपौरुषे प्रतिहते हतमानो महासुरः नैच्छद्गदां दीयमानां हरिणा विगतप्रभः जग्राह त्रिशिखं शूलं ज्वलज्वलनलोलुपं यज्ञाय धृतरूपाय विप्रायाभिचरन्यथा तदोजसा दैत्यमहाभटार्पितं चकासदन्तःख उदीर्णदीधिति चक्रेण चिच्छेदनिशातनेमिना हरिर्यथा तार्क्ष्यपतत्रमुज्झितं वृक्णे स्वशूले बहुधारिणा हरेः प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्धरोषः स कठोरमुष्टिना नदन् प्रहृत्यान्तरधीयतासुरः तेनेथ माहतः क्षत्तः भगवानादिसूकरः नाकम्पतमनाः क्वापि स्रजाहत इव द्विपः अथोरुधासृजन्मायां योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रस्ता मेनिरेस्योपसंयमम् प्रववुर्वायवश्चण्डास्तमः पांसवमैरयन् दिग्भ्यो निपेतुर्ग्रावाणः क्षेपणैः प्रहिता इव द्यौर्नष्टभगणाभ्रौगैः सविद्युत्स्तनयित्नुभिः वर्षद्भिः पूयकेशासृग्विण्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्त नानायुधमुचो नघ दिग्वाससो यातु धान्यः शूलिन्यो मुक्तमूर्धजाः बहुभिर्यक्षरक्षोभिः पत्यश्वरथकुञ्जरैः आततायिभिरुत्सृष्टा हिंस्रावाचोतिवैशसाः प्रादुष्कृतानां मायानामासुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुङ्क्तदयितं त्रिपात् तदादिते समभवत्सहसा हृदि वेपथुः स्मरन्त्या भर्तुरादेशं स्तनाच्छासृक् प्रसुश्रुवे विनष्टासु स्वमायासु भूयश्चाव्रज्य केशवं रुषोपगूहमानो मुं ददृशेव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तं वज्रसारैरधोक्षजः
करेण कर्णमूले हन् यथा त्वाष्ट्रं मरुत्पतिः स आहतो विश्वजिता ह्यवज्ञया परिभ्रमद्गात्र उदस्तलोचनः विशीर्णबाह्वङ्घ्रिशिरोरुहोपतद् यथा नगेन्द्रो लुलितो नभस्वता क्षितौषयानं तमकुण्ठवर्चसं करालदंष्ट्रं परिदष्टदच्छदम् अजादयो वीक्ष्य शशंसुरागता अहो इमां को नु लभेत संस्थितिं यं योगिनो योगसमाधिनारहो ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यऋषभः पदाहतो मुखं प्रपश्यंस्तनुमुत्ससर्जः एतौ तौ पार्षदावस्य शापाद्यातावसद्गतिं पुनः कतिपयैस्थानं प्रपत्स्येतेह जन्मभिः देवा ऊचुः नमो नमस्तेऽखिलयज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये दिष्ट्या हतोऽयं जगतामरुन्तुदः त्वत्पादभक्त्या वयमीश निर्वृताः मैत्रेय उवाच एवं हिरण्याक्षमसह्य विक्रमं ससादयित्वा हरिरादिसूकरः जगामलोकं स्वमखण्डितोत्सवं समीडितः पुष्करविष्टरादिभिः मया यथानूक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितं यथा हिरण्याक्ष उदारविक्रमो महामृधे क्रीडनवन्निराकृतः सूत उवाच इति कौशारवाख्यातामाश्रुत्य भगवत्कथां क्षत्तानन्दं परं लेभे महाभागवतो द्विजः अन्येषां पुण्यश्लोकानामुद्दामयशसां सताम् उपश्रुत्य भवेन्मोदः श्रीवत्साङ्कस्य किं पुनः योगजेन्द्रं जशक्रस्तं ध्यायन्तं चरणाम्बुजं क्रोशन्तीनां करेणूनां कृच्छ्रतो मोचयद्रुतं तं सुखाराध्यं ऋजुभिः अनन्यशरणैर्नृभिः कृतज्ञ को न सेवेत दुराराध्यमसाधुभिः यो वै हिरण्याक्षवधं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायत्यनुमोदतेऽञ्जसा विमुच्यते ब्रह्मवधादपि द्विजाः एतन्महापुण्यमलं पवित्रं धन्यं यशस्यं पदमायुराशिषां प्राणेन्द्रियाणां युधिशौर्यवर्धनं नारायणोऽन्ते गतिरङ्गशृण्वताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नाम एकोनविंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गो